श्रीगणेशाय नमः। ॐ अस्य श्रीपञ्चमुखहनुमत्कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुखविराट् हनुमानदेवता ह्रीं बीजम् श्रीं शक्तिः क्रौं कीलकम् क्रूं कवचम् क्रैं अस्त्राय पट इति दिग्बन्धः। श्रीगरुड उवाच अथ ध्यानम् प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतम् देवदेवेन ध्यानम् हनुमतः प्रियम् पञ्चवक्त्रम् महाभीमम् त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तम् सर्वकामार्थसिद्धिदम् पूर्वम् तु वानरम् वक्त्रम् कोटिसूर्यसमप्रभम् दंष्ट्राकरालवदनम् भ्रुकुटीकुटलेक्षणम् अस्यैव दक्षिणम् वक्त्रम् नारसिंहमहाद्भुतम् अत्युग्रतेजो वपुषम् भीषणम् भयनाशनम् पश्चिमङ्गारुडम् वक्त्रम् वक्रतुण्डम् महाबलम् सर्वनागप्रशमनम् विषभूतादिकृन्तनम् उत्तरम् सौकरम् वक्त्रम् कृष्णम् दीप्तम् नभोपमम् पातालसिंहसवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वम् हयाननम् घोरम् दानवान्तकरम् परम् येन वक्त्रेण विप्रेन्द्र तारकाख्यम् महासुरम् जघानशरणम् तस्यात् सर्वशत्रुहरम् परम् ध्यात्वा पञ्चमुखम् रुद्रम् हनुमन्तम् दयानिधिम् खड्गम् त्रिशूलम् खट्वाङ्गम् पाशमङ्कुशपर्वतम् मुष्टिम् कौमोदकीम् वृक्षम् ध्यायन्तम् कमण्डलुम् भिन्दिपालम् ज्ञानमुद्राम् दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि ध्यायन्तम् भजाम्यहम् प्रातासनोपविष्टन्तम् सर्वाभरणभूषितम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयम् देवम् हनुमद्विश्वतोमुखम् चास्यमच्युतमनेकविचित्रवर्णम् वक्त्रम् शशाङ्कशिखरम् कपिराजवर्यम् पीताम्बरादिमुकुटैरुपशोभिताङ्गम् पुङ्गाक्षमाद्यमनिशम् मनसा स्मरामि मर्कटेशम् महोत्साहम् सर्वशत्रुहरम् परम् शत्रुम् संहरमावरक्ष श्रीमन्नापदमुद्धर ॐ हरिमर्कटमर्कट मन्त्रमिदम् परिलिख्यति लिख्यति वामतले यदि नश्यति शत्रुकुलम् यदि मुञ्चति वामदता ॐ हरिमर्कटाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नारसिंहाय सकलभूतप्रमथनाय स्वाहा ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशङ्कराय स्वाहा ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्छन्दः पञ्चमुखवीरहनुमानदेवता हनुमान् इति बीजम् वायुपुत्र इति शक्तिः अञ्जनीसुत इति कीलकम् श्रीरामदूत हनुमत्प्रसारसिद्ध्यर्थे जपे विनियोगः ॐ अञ्जनीसुताय अङ्गुष्ठाभ्याम् नमः हृदयाय नमः ॐ रुद्रमूर्तये तर्जनेभ्याम् नमः शिरसे स्वाहा ॐ वायुपुत्राय मध्यमाभ्याम् नमः शिखायै वषट् ॐ अग्निगर्भाय अनामिकाभ्याम् नमः कवचाय हुम् ॐ रामदूताय कनिष्ठिकाभ्याम् नमः नेत्रत्रयाय वौषट्
ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्यां नमः अस्त्राय फट् अथ ध्यानम् वन्दे वानरनारसिंह खगराट् क्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणम् त्रिपञ्चनयनम् दैदीप्यमानम् रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलम् षट्वाङ्गम् पणिभूरुहम् दशभुजम् सर्वारिवीरापहम् ॐ श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनकारणाय महाबलप्रचण्डाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीवनि सञ्जीवित अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीतासहितरामवरप्रदाय षट्प्रयोग अगमपञ्चमुख वीरहनुमन्मन्त्रजपे विनियोगः ॐ हरिमर्कटमर्कटाय बं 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 वौ षट् स्वाहा ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा ॐ हरिमर्कटमर्कटाय खें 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 मारणाय स्वाहा ॐ हरिमर्कटमर्कटाय लुं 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 आकर्षितसकलसम्पत्कराय स्वाहा ॐ हरिमर्कटमर्कटाय धं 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 शत्रुस्तम्भनाय स्वाहा ॐ टं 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 कूर्ममूर्तये पञ्चमुखवीरहनुमते परयन्त्र परतन्त्र उच्चाटनाय स्वाहा ॐ कं खं गं घं गं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं शं सं हं लं क्षं स्वाहा ॐ पूर्वकपिमुखाय पञ्चमुखहनुमते टं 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 सकलशत्रुसंहारणाय स्वाहा ॐ दक्षिणमुखाय पञ्चमुखहनुमते करालवदनाय नारसिंहाय ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः सकलभूतप्रेतदमनाय स्वाहा ॐ पश्चिममुखाय गरुडाननाय पञ्चमुखहनुमते मं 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 सकलविषहराय स्वाहा ॐ उत्तरमुखाय आदिवराहाय लं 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 नृसिंहाय नीलकण्ठमूर्तये पञ्चमुखहनुमते स्वाहा ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजन निर्वाहकाय स्वाहा ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय सीताशोकनिवारणाय श्रीरामचन्द्रकृपापादुकाय महावीर्यप्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीरहनुमते स्वाहा भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह परयन्त्र परतन्त्रोच्चाटनाय स्वाहा सकलप्रयोजननिर्वाहकाय पञ्चमुखवीरहनुमते श्रीरामचन्द्रवरप्रसादाय जं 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 स्वाहा इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणम् द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणम् पञ्चवारं पठेन्नित्यं सर्वलोकवशम्